गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते द्वादश स्कंधे अथ षष्ठो अध्यायः। श्री सूत उवाच एतन्निशम्य मुनिनाभिहितं परीक्षिद् व्यासात्मजेन निखिलात्मदृशासमेन तत्पादमूलमुपसृत्य न तेन मूर्ध्ना बद्धाञ्जलिस्तमिदम् आह सविष्णुरातः। श्री राजोवाच सिद्धोऽस्म्यनुग्रहीतोऽस्मि भवता करुणात्मना श्रावितो यच्च मे साक्षात् अनादिनिधनो हरिः नात्यद्भुतमहं मन्ये महतामच्युतात्मनाम् अज्ञेषु तापतप्तेषु भूतेषु यद अनुग्रहः पुराणसंहितामेतां श्रौस्म भवतो वयं यस्यां खलु उत्तमश्लोको भगवान् अनुवर्ण्यते भगवंस्तक्षकादिभ्यो मृत्युभ्यो न बिभेव्यहम् भगवंस्तक्षकादिभ्यो मृत्युभ्यो न बिभेम्यहं प्रविष्टो ब्रह्मनिर्वाणम् अभयं दर्शितं त्वया अनुजानीहि मां ब्रह्मन् वाचं यच्छाम्यधोक्षजे मुक्तकामाशयं चेतः प्रवेश्य विसृजाम्यशून् अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदम्। श्री सूत उवाच इति युक्तस्तमनुज्ञाप्य भगवान् बादरायणिः जगाम भिक्षुभिः साकं नरदेवेन पूजितः परीक्षिदपि राजर्षिरात्मन्यात्मानमात्मना समाधाय परं दद्या वस्पन्दाशुर्यथा तरुः प्राकुले बर्हिष्यासीनो गंगाकुल उदङ्मुखः ब्रह्मभूतो महायोगी निस्सङ्गश्छिन्न संशयः तक्षकः प्रहितो विप्राः क्रुद्धेन द्विजसूनुना हन्तु कामो नृपं गच्छन् ददर्श पथि कश्यपम् तं तर्पयित्वा द्रविणैर्निर्वर्त्य विषहारिणं द्विजरूपप्रतिच्छन्नः कामरूपो दशनृपं ब्रह्मभूतस्य राजर्षेर्देहो हि गरलाग्निना बभूव भस्मसात् सद्यः पश्यतां सर्वदेहिनां हाहाकारो महानासीत् भुवि खेदिक्षु सर्वतः विस्मिता ह्यभवन् सर्वे देवासुरनरादयः देवदुन्दुभयो नेदुर्गन्धर्वाप्सरसो जगुः बभ्रशुः पुष्पवर्षाणि विबुधाः साधुवादिनः जन्मेजयः स्वपितरं श्रुत्वा तक्षकभक्षितं यथा जुहाव संक्रुद्धो नागान् सत्रे सह द्विजैः सर्पसत्रे समिद्धाग्नौ दह्यमानान् महोरगान् द्रष्टवेन्द्रं भयसंविघ्न तक्षकः शरणं ययौ अपश्यंस्तक्षकं तत्र राजा परीक्षितो द्विजान् उवाच तक्षकः कस्मान् न दह्येतोर्गाधमः तं गोपायति राजेन्द्र
शक्रः शरणम् आगतं तेन संस्तम्भितः सर्पस् तस्मान्नाग्नौ पतत्यसौ। पारीक्षित इति श्रुत्वा प्राहर्त्विज उदारधे सहेन्द्रस्तक्षको विप्रा नाग्नौ किमिति पात्यते। तच्छ्रुत्वा जुहुर्विप्राः सहेन्द्रं तक्षकं मखे तक्षकासु पतश्वेह सहेन्द्रेण मरुत्वता। इति ब्रह्मोदिताक्षेपैः स्थानादिन्द्रः प्रचालितः बभूव सम्भ्रान्तमतिः सविमानः स तक्षकः। तं पतन्तं विमानेन सह तक्षकम् अम्बरात् विलोक्याङ्गिरसः प्राह राजानं तं बृहस्पतिः। नैष त्वया मनुष्येन्द्र वधमर्हति सर्पराट् अनेन पीतममृतमथ वा अजरामरः। जीवितं मरणं जन्तोर्गतिः स्वेनैव कर्मणा राजंस्ततोऽन्यो नान्यस्य प्रदाता सुखदुःखयोः। सर्पचौराग्निविद्युद्भ्यः क्षुत्रव्याध्यादिभिर्नृप पञ्चत्वमृच्छते जन्तुर्भुङ्क्त आरब्धकर्म तत्। तस्मात् शत्रमिदं राजन् संस्थीयेताभिचारिकं सर्पा अनागशो दग्धा जनैर्दिष्टं हि भुज्यते। श्री सूत उवाच। इति युक्तः स तथेत्याह महर्षेर्मानयन् वचः सर्पसत्रादुपरतः पूजयामास वाक्पतिं। सैषा विष्णोर्महामाया बाध्यया लक्षणायया मोहयन्त्यस्यैवात्मभूता भूतेषु गुणवृत्तिभिः। न यत्र दम्भित्यभया विराजिता मायात्मबाधेश कृदात्मबाधभिः। न यद्विवादो विविधस्तदाश्रयो मनश्च सङ्कल्पविकल्पवृत्ति यत्। न यत्र सृज्यं सृजतो भयोः परं श्रेयश्च जीवस्त्रिभिरन्वितस्त्वहं तदेतदुत्सादितबाध्यबाधकं निषिद्ध चोर्मीन् विरमेत स्वयं मुनिः। परं पदं वैष्णवं मामनन्ति तद् यन्नेति नेतीत्यतदुत्सिश्रक्षवः विसृज्य दौरात्म्यमनन्यसौहृदा हृदोपगुह्यावसितं समाहितैः। त एतदधिगच्छन्ति विष्णोर्यत् परमं पदम् अहं ममेति दौर्जन्यं न येषां देहगेहजम्। अतिवादांस्तितिक्षेत् नावमन्येत कञ्चन न चेमं देहमाश्रित्य वैरं कुर्वीत केनचित्। नमो भगवते तस्मै कृष्णाया कुण्ठमेधसे यत्पादाम्बुरुहध्यानात् संगीतामध्यगामिमाम्। श्री शौनक उवाच। पैलादिभिर्व्यासशिष्यैर्वेदाचार्यैर्महात्मभिः वेदाश्च कतिधा व्यस्ता एतत् सौम्याभिदेहिनः। श्री सूत उवाच। समाहितात्मनो ब्रह्मणः परमेष्ठिनः हृद्याकाशादभून्नादो वृत्तिरोधाद्विभाव्यते। यदुपासनया ब्रह्मन् योगिनो मलमात्मनः द्रव्यक्रियाकारकाख्यं
धूत्वा यान्ति पुनर्भवं ततो भूत्रिवृदोङ्कारो यो व्यक्तप्रभवः स्वराट् यत्तल्लिङ्गं भगवतो ब्रह्मणः परमात्मनः शृणोति या इमं स्फोटं सुप्तश्रोत्रे च शून्यदृक् येन वाग्व्यज्यते यस्य व्यक्तिराकाश आत्मनः स्वधाम्नो ब्रह्मणः साक्षात् वाचकः परमात्मनः स सर्वमन्त्रोपनिषद् वेदबीजं सनातनं तस्य या संस्त्रयो वर्णा अकाराद्या भृगुद्वः धारयन्ते यैस्त्रयो भावा गुणनामार्थवृत्तयः ततोऽक्षरसमाम्नायं सृजत् भगवान् जः अन्तस्थोष्मस्वर स्पर्श ह्रस्वदीर्घादिलक्षणं तेनासौ चतुरो वेदांश चतुर्भिवर्धनैर्विभुः तेनासौ चतुरो वेदांश चतुर्भिर्वदनैर्विभु सव्याहृतिकांसोऽङ्काराश्चातुर्होत्रविवक्षया पुत्रानध्यापयत्तांस्तु ब्रह्मर्षीन् ब्रह्मकोविदान् ते तु धर्मोपदेष्टारः स्वपुत्रेभ्यः समादिशन् ते परम्परया प्राप्तास्तच्छिष्यैर्धृतव्रतैः चतुर्युगेष्वथ व्यस्ता द्वापरादौ महर्षिभिः क्षीणायुषः क्षीणसत्त्वान् दुर्मेधान् वीक्ष्य कालतः वेदान् ब्रह्मर्षयो व्यस्यन् हृदयस्थाच्युतचोदिताः अस्मिन्नप्यन्तरे ब्रह्मन् भगवन् लोकभावनः ब्रह्मेशाद्यैर्लोकपालैर्याचितो धर्मगुप्तये पराशरात् सत्यवत्याम् अंशांशकलया विभुः अवतीर्णो महाभाग वेदं चक्रे चतुर्विधं ऋग् अथर्वयजुः साम्नां राशीनुद्धृत्य वर्गशः चतस्रः संहिताश्चक्रे मन्त्रैर्मणिगणा इव तासां सा चतुरः शिष्यानुपाहूय महामतिः एकैकां संहितां ब्रह्मन् एकैकस्मै ददौ विभुः पैलाय संहितामाद्यां बृहव्रजाख्यामुवाचः वैशम्पायन संज्ञाय निगदाख्यं यजुर्गणं साम्नां जैमिनये प्राह तथा छन्दोगसंहिताम् अथर्वाङ्गिरसी नाम स्वशिष्याय सुमन्तवे पैलः स्वसंहितामुचे इन्द्रप्रमितये मुनिः भास्कलाय च सोऽप्याह शिष्येभ्यः संहितां श्वकाम् चतुर्धाव्यस्य बोध्याय याज्ञवल्क्याय भार्गव पराशरायाग्निमित्रे इन्द्रप्रमितिरात्मवान् अध्यापयत् संहितां स्वां माण्डूकेयं ऋषिं कविं तस्य शिष्यो देवमित्रः सौभर्यादेव्य ऊचिवान् साकल्यस्तत्सुतः स्वां तु पञ्चधाव्यस्य संहितां वास्यमुद्गलशालीय गोखल्यशिशिरेष्वधात् जातुकर्ण्यश्च तच्छिष्यः सनिरुक्तां ससंहितां बलाकपैजवैताल विरजेभ्यो ददौ मुनिः
वास्कलिः प्रतिशाखाभ्यो वालखिल्याख्यसंहितां चक्रे वालाय निर्भज्यः कासारश्चैव तां दधुः बहव्रचाः संहिता ह्येता एभिर्ब्रह्मर्षिभिर्धृताः श्रुत्वैतच्छन्दसां व्यासं सर्वपापैः प्रमुच्यते वैशम्पायन शिष्या वै चरकार्द्वयवो अभवन् यच्चेरुर्ब्रह्महत्याः क्षपणं स्वगुरोर्व्रतं याज्ञवल्क्यश्च तच्छिष्ये आहाहो भगवन् कियत् चरितेनाल्पसाराणां चरिष्येऽहं सुदुश्चरम् इति युक्तो गुरुर्प्याह कुपितो याह्वलं त्वया विप्रावमन्त्रा शिष्येण मदधीते त्यजाश्विते देवरातसुतः सोऽपि छर्दित्वा यजुषां गणं ततो गतोऽथ मुनयो दद्रशुस्तान् यजुर्गणान् यजूंसि तित्तिरा भूत्वा तल्लोलुपतया ददुः तैत्तिरीया इति यजुः शाखा आसन् सुपेशलाः याज्ञवल्क्यस्ततो ब्रह्मन् छन्दास्यधिगवेशयन् गुरोर्विद्यमानानि सुपतस्थैर्कमीश्वरम्। श्री याज्ञवल्क्य उवाच। ओम नमो भगवते आदित्यायाखिलजगतामात्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि चाकाश इवोपाधिना व्यवधीयमानो भवानेक एव क्षणलौ निमेषा वयवोपचित संवत्सरगणेनापामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहावाव विबुधर्षभ सवितरदस्तपत्यनुशुवन् महरहराम्नाय विधिनोपतिष्ठम् आनानाम् अखिलदुरितव्रजनबीजावभर्जन् भगवतः समभिधीमहि तपनमण्डलं या इह्वाव स्थिरचरनिकराणां निजनिकेतानां मन इन्द्रियासुगणाननात्मनः स्वयम् आत्मान्तर्यामी प्रचोदयति य एवेमं लोकमतिकरालवदनान्धकार संज्ञा जगर ग्रहगिलितं मृतकमिव विचेतनम् अवलोक्यानुकम्पया परम कारुणिक ईक्षयैवोत्थाप्याहरनुशवनं श्रेयसि स्वधर्माख्यात्मावस्थाने प्रवर्तयत्येव निपतिरिवा साधूनां भयम् उदीरयन्नटति परित आशापालैस्तत्र तत्र कमलकोशाञ्जलिभिरुपहृतार्हणः अथ हा भगवंस्तव चरणनलिनयुगलं त्रिभुवन गुरुभिर्वन्दितम् अहं यातयामि यजुः काम उपसरामीति। श्री सूत उवाच। एवं स्तुतः स भगवान् बाजीरूपधरो हरिः यञ्जूस्य यातयामाने मुनये दातुप्रसादितः यजुर्भिर्करोच्छाखा 10-500 जग्रहुर्वाजसन्न्यस्ताः काण्डमाद्यन्दिनादयः जैमिनेः सामगस्यासीत् सुमन्तुस्तनयो मुनिः शृण्वांस्तु तत्सुतस्ताभ्याम् एकैकां प्राह संहितां सुकर्मा चापि तच्छिष्यः सामवेदतरोर्महान् सहस्रं संहिताभेदं चक्र
चक्रे साम्नां ततो द्विजः हिरण्यनाभः कौशल्यः पौष्यञ्जिश्च सुकर्मणः शिष्यौ जग्रहतुश्चान्ये आवन्त्यो ब्रह्मवित्तमः उदीच्याः सामगाः शिष्या आसन् पञ्चशतानि वै पौष्यञ्जावन्त्ययोश्चापि तांश्च प्राच्यान् प्रचक्षिते लौगाक्षिर्माङ्गलिः कुल्यः कुशीदः कुक्षिरेव च पौष्याञ्जिष्या जग्रहुः संगीतास्ते शतं शतं क्रतो हिरण्यनाभस्य चतुर्विंशतिसंगीताः शिष्य ऊचे स्वशिष्येभ्यः शेषा आवन्त्य आत्मवात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादश स्कन्धे वेदशाखा प्रणयनं नाम षष्ठोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ सप्तमोऽध्यायः। श्रीसूत उवाच अथर्ववित् सुमन्तुश्च शिष्यमध्यापयत् स्वकां संहितां सोऽपि पथ्याय वेददर्शाय चोक्तवान् सौक्लाय निर्ब्रह्मबलिर्मोदोषः पिप्पलायनिः वेददर्शस्य शिष्यास्ते पथ्यशिष्यानथो शृणु कुमुदः शुनको ब्रह्मन् जाजलिश्चाप्यथर्ववित् बभ्रुः शिष्योत्थाङ्गिरसः सैन्धवायन् एव च अधीयेतां संहिते द्वे सावर्ण्याद्यास्तथा परे नक्षत्रकल्पः शान्तिश्च कस्यपाङ्गिरसादयः एते अथर्वणाचार्याः शृणु पौराणिकान् मुने त्रय्यारुणिः कस्यपश्च सावर्णकृतव्रणः वैशम्पायनहारितौ षड्वै पौराणिका इमे आधीयन्त व्यासशिष्यात् संहितां मत्पितुर्मुखात् एकैकामहमेतेषां शिष्याः सर्वाः समध्यगां कश्यपोऽहं च सावर्णी रामशिष्यो कृतव्रणः अधीमहि व्यासशिष्यात् चतस्रो मूलसंहिताः पुराणलक्षणं ब्रह्मर्षिभिर्निरूपितं शृणुष्य बुद्धिमाश्रित्य वेदशास्त्रानुसारतः सर्गोऽस्याथ विसर्गश्च वृत्तिरक्षान्तराणि च वंशो वंशानुचरितं संस्थाहेतुरुपाश्रयः दर्शभिर्लक्षणैर्युक्तं पुराणं तद्विदो विदुः केचित् पञ्चविधं ब्रह्मन् महदल्पव्यवस्थया अव्याकृतगुणक्षोभान् महत्तस्त्रिव्रतोऽहमः भूतमात्रेन्द्रियार्थानां सम्भवः सर्ग उच्यते पुरुषानुगृहीतानाम् एतेषां वासनामयः विसर्गोऽयं समाहारो बीजाद्बीजं चराचरं वृत्तिर्भूतानि भूतानां चराणामचराणि च कृताश्वेन नृणां तत्र कामाच्चोदनयापि वा रथाच्युतावतारेह विश्वस्यानुयुगे युगे तिर्यङ्गमर्त्यर्षि देवेषु हन्यन्ते यस्त्रयीद्विषः मन्वन्तरं मनुर्देवा मनुपुत्राः सुरेश्वरः ऋषयोऽशावतारश्च हरेः षड्विधमुच्यते राज्ञं ब्रह्मप्रसूतानां वंशस्त्रैकालिकोऽन्वयः वंशानुचरितं तेषां वृत्तं
तं वंशधराश्च ये नैमित्तिकः प्राकृतिको नित्य आत्यन्तिको लयः संस्थेति कविभिः प्रोक्ता चतुर्धाश्च स्वभावतः हेतुर्जीवोऽस्य सर्गादेर्विद्याकर्मकारकः अविद्याकर्मकारकः यं चानुशयनं प्राहुरव्याकृतम् उतापरे यं चानुशयनं प्राहुरव्याकृतमुतापरे व्यतिरेकान्वयो यस्य जाग्रतस्वप्नसुषुप्तिषु मायामयेषु तद्ब्रह्म जीववृत्तिस्वपाश्रयः पदार्थेषु यथा द्रव्यं सन्मात्रं रूपनामसु बीजादिपञ्चतान्तासु ह्यवस्थासु युतायुतं विरमेत यदा चित्तं हित्वा वृत्तित्रयं स्वयं योगेन वा तदात्मानं वेदेहाया निवर्तते एवं लक्षणलक्ष्याणि पुराणानि पुराविदः मुनयोऽष्टादश प्राहुः क्षुल्लकानि महान्ति च ब्राह्मं पाद्मं वैष्णवं च शैवं लिङ्गं सगारुणम् नारदीयं भागवतम् आग्नेयं स्कान्दसंगीतं भविष्यं ब्रह्मवैवर्तं मार्कण्डेयं सवामनं वाराहं मात्स्यं कौर्मं च ब्रह्माण्डाख्यामिति त्रिषट् ब्रह्मन्निदं समाख्यातं शाखाप्रणयनं मुनेः शिष्यप्रशिष्याणां ब्रह्मतेजो विवर्धनम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे 7मो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।